नमस्ते प्रिय प्रेक्षकाः अहमत्र श्रीमद् वेदव्यासेन विरचितायाः भगवद्गीतायाः अर्जुनविषादयोगमिति प्रथम अध्यायात् समुद्धृतः 35 श्लोकः अत्र अवतारयामि। एतान्न हन्तुमिच्छामि ज्ञतोऽपि मधुसूदन अभित्रैलोक्यराज्यस्य खेदो किं नु महीकृते। अथ श्लोकस्य अस्य पदच्छेदः। एतान् न हन्तुम् इच्छामि ज्ञतः अपि मधुसूदन अपि त्रैलोक्यराज्यस्य हेतोः किं नु महीकृते। अथ श्लोकस्य अस्य अन्वयः। हे मधुसूदन ज्ञतः अपि त्रैलोक्यराज्यस्य हेतोः अपि हेतान् हन्तुम् अहं न इच्छामि किं नु महीकृते। अथ श्लोकस्य अस्य सारांशः। हे कृष्ण, यदि अहं येभिः हतः अपि त्रैलोक्यराजाधिपत्यहेतोः अपि तान् हन्तुम् अहं नेच्छामि। भूम्यर्थं किं नु। धन्यवादः।